बिल्वाष्टकम्। त्रितलं त्रिगुणाकारं त्रिनेत्रं च त्रयायुधं त्रिजन्म पापसंहारम् एकबिल्वं शिवार्पणं त्रिशाकै बिल्वपत्रैः च अर्चित्रैः कोमलैः शुभैः तव पूजां करिष्यामि एकबिल्वं शिवार्पणं कोटिकन्या महादानं तिलपर्वतकोटयका काञ्चनं शैलतानेन एकबिल्वं शिवार्पणं काशीक्षेत्रनिवासं च कालभैरवदर्शनं प्रयागे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम् इन्दुवारे वृतं स्थित्वा निराहारो महेश्वरः नक्त्यं योष्यामि देवेश एकबिल्वं शिवार्पणम् रामलिङ्गप्रतिष्ठा च वैवाहिककृतं तथा काले च सन्तानम् एकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रैः च आयुधं शिवपूजनं कृतं नाम सहस्रेण एकबिल्वं शिवार्पणम् उमया सह देव च नन्दिवाहनमेव च भस्मलेपन सर्वाङ्गम् एकबिल्वं शिवार्पणम् सालग्रामेषु विप्राणं तथा कालं दशकोपयोः यज्ञकोटिसहस्रेश एकबिल्वं शिवार्पणम् तन्तिकोटिसहस्रेषु अस्माभिर्कृतं ततो कोटिकन्या महादानम् एकबिल्वं शिवार्पणम् बिल्वानां दर्शनं पुण्यं स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् सहस्रवेदपाठेषु पम्पस्तपुण्यं च अनेकवृतकोटीनाम् एकबिल्वं शिवार्पणम् आनन्दसहस्रेषु सहस्रपानयं तथा अनेकजन्मपापानि एकबिल्वं शिवार्पणम् बिल्वाष्टक इदं पुण्यं यः पठे शिवसन्निधौ शिवलोकमहाप्नोति एकबिल्वं शिवार्पणम्।